ராம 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 ராம் ராம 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 ராம். ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம். டுடே 22nd Sargam. Ravanan is fixing a date. Before that date, Sita Devi has to accept his willingness to marry Ravana. Like that, Ravanan is setting a date. This is within this day. You have to say your decision. Like that. That chapters is totally around 47 slokams are there. This is chanting by S. Janardhanan, Chennai. All are requested to pray for your family and surroundings and the nations and the universe for a healthy and wealthy life. Dvavimsah sargah. During these slokams, in between, any abnormal sound comes, that is, the sounds created by, sounds made by Goddess Sita Devi due to the place of Sri Lanka is very hot. At that place, she might be having some sound of cough. If it is appears, you kindly observe and pray for her. Cough has to be relief very soon. And for your family also, it will be good for a healthy and wealthy life. Dvavimsah sargah. Avativitanam. Sitaya vasanam shridva barsham rakshasadibah pradyuvacha dadaha sitam vibriyam priyadarshanam yata yata santvayita vashyah strinam tada tada yata yata priyam vagdaha paribudastada tada sanniyachadi me krotam dvayi kama samudhitah tramoto amarghamashadhya hayaniva shusharadihi vamaha kamo manushyanam yasmin kila nibadhyate jane dasmin stavan grosha स्नेहच्च किल जायते ये तस्मात् कारणान्त द्वां खादयामि वरानने वदार्हमावमानार्हं मिथ्या प्रवर्जिते रदां वरुषाणि हवाघ्यानि यानि यानि प्रविशि मां देषु देषु वतो युद्धस्तव मैथिली दारुणः एवमुक्त्वा तु वैदेही रावणो राक्षसादिवः क्रोधसंरग्धसंयुक्तः सीतामुद्धरमब्रवीत् द्वौ माशौ रषितं यौ मे यो अवस्थिते मया ग्रदः तदः शयनमारोह मम द्वं वरवर्णिनिः द्वाप्यमूर्ध्वं तु माशाभ्यं भर्तारं मामनिच्छतिं मम द्वां प्रादराशार्धे सुदाच्छेद्यस्ति कण्डचः दां तर्जमानां सम्प्रेष्य राक्षसेन्द्रन जानकीं देवगन्धर्वकन्यास्ता विषेतुर्विपुलेक्षणाः ओष्ठप्रागरैर्वग्रैः नेत्रैः सदा पराः सीतामाश्वासयो मा सुस्तरिजितं तेन रक्षसाः दाविराश्वासिता सीता रावणं राक्षसादिपम् उवाचात्महितं वाक्यं
वृत्तशौण्डीर्यगर्वितं नूनं नथे जनः कच्चिदस्ति निच्चरे संस्थितः निवारयति यो नध्वां कर्मणो अस्मात् विगर्हितात् मां हि धर्मात्मन मत्पत्नीं शशिमेव शशीपदे द्वतन्यस्त्रीषु लोकेषु प्रार्थयेन् मनसाभिगः राक्षसादमरामस्य भार्याममिदतेजसः उद्धवानसि यद्भावं क्व कदक्षते मोक्ष्यसे यथा तृप्तश्च मातङ्ग शशच्च सहितो वने तथा द्विरदवत्रामस्त्वं नीचच्छध्वत्संवृतः सत्त्वमिश्ववागुणातं वैहीशिबन्निह न लज्जसे सक्षुषोर्विषयं दस्य न दावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले श्रितौ न पतिते कस्मान् मामनार्यनिरीक्षतः दश्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च घतं व्याहरतो मां ते न जिह्वा व्यवशीर्यते अशन्ते शात्थुरामस्य दवश्चानुबालनात् नध्वां कुर्मि दशग्रीव भस्मार्घतेजसाः नावहद्दुमहं शक्या दश्य रामस्य धीमदः विधिस्तववतार्दाय विहितो नात्र संशयः शूरेण धनदप्रात्रा बलैः समुदितेन च अबोह्यो रामं कस्माति दारशौर्यं द्वया कृतं सीताया वसनं श्रुत्वा पुरुषं राक्षसादिवः विवृध्य नयने क्रूरे जानकीमन्ववैषत् नीलजिमुदशङ्काशो महाभुजशिरोधरः सिंहसद्वगति श्रीमान् दिब्धजिह्वाग्रलोचनः सलाग्रमुकुट प्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्फुरङ्कृतागितविभूषणः शोणिशूद्रेण महता मेषकेण सुसंवृतः अमृतोद्भातनन्देन भुजगेन वमन्दरः दाभ्यां च परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः सुषुभे असलसङ्कास शृङ्गाभ्यामिव मन्दरः तरुणानित्यवर्णाभ्यं कुण्डलाभ्यं विभूषितः रक्तपल्लवपुष्पाभ्यामोचो गाभ्यामिवाचलः सकल्पवृषप्रतिमो वसन्तैव मूर्तिमान् श्मशानशैत्यप्रतिमो भूषितो अभिभयङ्करः आवेक्ष्यमाणो वैदेहीं कोपशग्ररग्धलोचन उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्भन्नमर्दहीनमनुब्रते नाशयं यहनुमध्य ध्यां सूर्यहर्षन्द्यामि वौजसाः इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्ति देशस्तदा सर्वा राक्षसीर्घोरदर्शनाः एकाशिमेककर्णानां च कर्णप्रवारणं ददाः गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम् हस्तिमाध्यपवेद्योः च गोपदीं बाधसौलिकाम् एकाक्षुमेघपादिं च मृदुपादीमपादिकाम् अधिमात्रश्रोग्रीवामधिमात्रकुशोदरे अधिमात्रश्येणेत्रं च दीर्घजिह्वाभजिह्विकाम् अनाशिकां सिंहमुखीं गोमिकीं शिगरिमुखीं यथा मद्वगचा सीता क्षिप्रं भवति जानकी तथा गुरुतराक्षस्य सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमै च सामदानाभिवेदनैः आवार्जयद वैदेहीं दण्डस्योद्यमनेन च यदि प्रतिसमानिध्य राक्षसेन्द्र पुनः पुनः काममन्युपरीदात्मा जानकीं पर्यदर्शयत् उभगम्य ददशिभ्रं राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवमिदं वशनमब्रवीत् मया क्रीडमहाराज सीताया किं धवनाय विवर्णया कृपणया मानुष्या राक्षसेश्वरः नूनमस्याः महाराजन दिव्यान् भोगसन्दमान् विददाद्यमरश्रेष्ठसव बाहुबलार्जितान् अकामां
कामयानस्य शरीरमुपदप्यते इच्छन्तीं कामयानस्य प्रतिर्भवति शोभनः एव मुक्तस्तु राक्षस्य समुक्षिप्तस्ततो बलि प्रहसन्मेघशङ्कासो राक्षसः सन्यवर्धनः प्रस्थितो च दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेच निवेचनं देवगन्धर्वकन्या च नागकन्या च सर्वदः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमं समैथिलीं धर्मपरामवस्थितां प्रवेबबाणं परिदध्य रावणः विहाय सीता मदनेन मोहितः स्वमेव पेष्म प्रविवेश भास्वरम् इति श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः राम राम जय राजा राम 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 जय सीताराम राम राम जय राजा राम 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 जय सीताराम जय बोल आंजनेय स्वामी की जय. This Srimad Valmiki Ramayana Sundarakandam continues.